सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। इमर्सनः कश्चन क्रैस्तधर्मगुरुः। भगवद्गीतातः आकृष्टः सः स्वस्य धर्मगुरुत्वं परित्यज्य भगवद्गीतायाः प्रचारे मग्नः अभवत्। तेषु एव दिनेषु इङ्ग्लेण्ड् देशे कार्लाइलः नाम कश्चन महादार्शनिकः अपि आसीत्। कदाचित् तेन सह मेलनाय इमर्सनः इङ्ग्लेण्ड् देशं गतः। तं दृष्ट्वा कार्लाइलः अपृच्छत्, आर्य, भवान् तु डालर् बहुलात् देशात् आगतः, मह्यं कीदृशम् उपायनम् आनीतं भवता इति। मम देशे महती सम्पत्तिः स्यात्, किन्तु सांस्कृतिकदृष्ट्या तु वयम् अकिञ्चनाः। अस्मदीया जातिः यूरोपिया, मतञ्च यहूदीयम्, अतः सांस्कृतिकसम्पत्तिः अत्र न कापि। एतादृशात् देशात् आगतः अहं कीदृशं वा उपायनं दातुं शक्नुयाम्? एवं कथयतः इमर्सनस्य नेत्राभ्याम् अश्रूणि निर्गतानि। तत् दृष्ट्वा कार्लाइलः सान्त्वनस्वरेण अवदत्, मित्र, मया उपायनं पृष्टं, भवता तु अश्रूणि स्राव्यन्ते, किमेतत् इति। क्षणं विरम्य इमर्सनः, मया अपूर्वम् एव उपायनं दीयते, किन्तु एतत् न मद्देशीयम्, अपि तु भारतीयम्। मम गुरुः पोथेवर्यः अपि प्रतिदिनम् एतत् पठति स्म इति उक्त्वा कोशात् एकां भगवद्गीतां निष्कास्य कार्लाइलाय दत्तवान्। एतत् उपायनं प्रीत्या स्वीकुर्वन् कार्लाइलः, मित्र, समानं चिन्तनं कदाचित् उभयत्र अपि दृश्यते इत्येतत् सत्यमेव। मया अपि भवते उपायनत्वेन दातुं भगवद्गीता एव आनीता अस्ति इति वदन् स्वकोशात् भगवद्गीतां निष्कास्य इमर्सनाय दत्तवान्। एकः अमेरिकीयः दार्शनिकः, अपरः इङ्ग्लेण्ड् देशीयः दार्शनिकः, किन्तु उभौ अपि परस्परम् उपायनीकुरुतः भारतीयां भगवद्गीताम्। उभयोः अपि महती श्रद्धा भगवद्गीताविषये।